लाढ्यो बृहद् व्याघ्रशायी महाञ्चाङ्गदेवः निरीक्षाग्रकुड्यागतं वीतगर्व समाधिस्थ मूर्तिं भजे ज्ञानदेवम् समाधिस्थ मूर्तिं भजे ज्ञानदेवम् चित्तीर्थयात्रामिषेणेति नीत्वा स्वसंवेद्यतत्त्वं न जानासि विष्णोः ततः प्रेषितः खे चरन्नाम देवः ततः प्रेषितः खेचरन् नाम देवः समाधिस्थमोतिं समाधिस्थमोतिं <ण्णाद> <ण्णाद> भज <ण्णाद> ज्ञानदेवं समाधिस्थमोतिं <ण्णाद> <ण्णाद> भज ज्ञानदेवम् पनोदार्ह दीक्षम् खलानिशवादापनोदार्ह दीक्षम् समाधिस्थ मूर्तिम् भजे ज्ञानदेवम् समाधिस्थ भजे ज्ञानदेवम् समा स्थम् पदाम्भोजते जस्फुरदिक्प्रदेशम् विधीन्द्रादिदेवैः सदा स्तूयमानम् विधीन्द्रादिदेवैः सदा स्तूयमानम् समाधिस्थमूर्तिम् भजे ज्ञानदेवम् ज्ञानदेवं मूर्तिं भजे ज्ञानदेवं समाधिस्थ मूर्तिं भजे ज्ञानदेवम् गदाशङ्खचक्रादिभिर्भावि दडित मुगुट जाता दडित मुगुट जाता धैरीप्य ते कोंडले कोण अवभेत्रीभुवाडा તન મન અલખડ વિસરો નર હર જાતે આરતી પાવે ધોરમ ગુટ શોભે